वेंकटनाथार्यः कवितार्केकेसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदा कृति सन्तः श्रीरङ्गपृथ्वीशचरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः। ఇది వచ్చి అధికార పరిగ్రహ పద్ధతి. ఎవరైతే అధికారాన్ని కోరుకుంటారో అటువంటి వాళ్ళు ఈ పద్ధతిని చదివితే వాళ్ళకి అధికారం వస్తుంది అని దేశికుల వారి అభిప్రాయం. స్టార్ట్ చేస్తాం. చెప్పండి దేవకి గారు మీరే. అధీష్టే అధీష్టే పాదుకా పాదుకా సామే సామే యస్యాః యస్యాః సాకేతవాసిభిః సాకేతవాసిభిః అన్వయ వ్యతిరేకాభ్యాం అన్వమీయత వైభవం. గోదాగిరిజ మోచిత స్థిరచరాన్ అయత్నతః కోసలాన్ జనపదాన్ ఉపాస్మహే యేషు కాంశ్చన బభూవ వత్సరాన్ దైవతం ధనుజ వైరిపాదుకాం. కమలారంగనాథం సామ్రాజ్య సంపదివ దాసజనోచిత త్వం రామేణ సత్యవచసా భరతాయ దత్తా సత్వాం నివేశ్య చరణావని భద్రపీఠే పృథ్వీం బుభోజ బుభుజే చ యశో విభూతిం. మీరు చెప్పండి మా భగవంతి అనురాధ. భోగాన్ గురుగారు. భోగాన్ అనన్యమనసాం మణిపాదుకే త్వం పుష్ణాసి హంతభజతాం అనుషంగ సిద్ధాన్ తేనైవ నూనమభవత్ భరతస్య సాధోః అప్రార్థితం తదిహ రాజ్యమవర్జనీయం. కళామాలిని మా దేవకి గారు మీరు రైస్ హ్యాండ్ చేయకండి మా. కళామాలిని రామప్రయాణ జనితం వ్యపనీయ శోకం రత్నాసనే స్థితవతి మణిపాదరక్షే పృథ్వీం నిజేన యశసా విహితోత్తరీయాం ఏకాతపత్ర తిలకాం భవతీవితేనే విజయ రామాజ్ఞయా పరవతి పరిగృహ్య రాజ్యం రత్నాసనం
रत्नासनम् रघुकुलोचितं रघुकुलोचितम् आश्रयन्ते आश्रयन्ति शुद्धा शुद्धाम् पदावनीं पदावनि पुनर्भवति पुनर्भवति वितेने वितेने स्वातन्त्र्य स्वातन्त्र्य लेशकलुषां लेशकलुषाम् भरतस्य कीर्तिं भरतस्य कीर्तिम् गायत्री पौलस्त्य औलस्त्य वीरवदन वीरवदन स्तबकावसानात् तबकावसानात् पुष्पाणि पुष्पाणि दण्डकवनेषु दण्डकवनेषु अपचेतुमिच्छोः अपचेतुमिच्छोः रक्षाधुरम् रक्षाधुरं धृतवती धृतवती मणिपादुके त्वम् मणिपादुके त्वं रामस्य रामस्य मैथिलसुतासहिते मैथिलसुतासहिते प्रचारे नमः प्रचारे प्रचारे भूमा मुकुन्दन् पादावने पादावनी प्रचल प्रचल चामरबृन्दमध्ये चामरभृण्डमध्ये भद्रासनाः भद्रासनाः तरगता तरगता भवती विरेजे भवती विरेजे आकीर्न आकीर्न दिव्यसलिले दिव्यसलिले कटके सुमेरोः पटके सुमेरोः अम्भोजिनीव अम्बोजिनीव कलहायित कलहायित हंसयूथा सयूथा अण्णन् मान्ये मान्ये प्रभूद्वहपदे रघुत्वकपते मणिपादुके त्वां मणिपादिके त्वां विन्यस्य विन्यस्य विग्रहवतीमिव विग्रहवतीनिव राज्यलक्ष्मीं राज्यलक्ष्मीम् आलोलम् आलोलम् अक्षवलयी अक्षवलयी हरतो जटावान् रतो जडावान् आलम्ब्य आलम्ब्य चामरम् चामरम् अनन्यमनाः अनन्यमनाः शिशेवे शिशेवे मुरलीकृष्णगाరు प्राप्ते दिवम् प्राप्ते दिवं दशरथे दशरथे भरते भरते विलक्षे विलक्षे पर्याकुलेषु पर्याकुलेषु परमुत्तर परमुत्तर कोसलेषु कोसलेषु त्वं चेत् त्वं चेत् उपेक्षितवती उपेक्षितवती तयिवा भविष्यत् कैवा भविष्यद् गोपायिताम् गोपायितां गुहसखस्य गुहसखस्य विभोः पदं तत् विभोः पदं तत् भ्रातुर्यदम्ब भ्रातुर्यदम्ब विरहात् विरहात् हरते विषण्णे भरते विषण्णे दाक्षिण्यम् दाक्षिण्यम् आश्रितवती आश्रितवती मणिपादुके त्वम् मणिपादुके त्वम् आसीत् आसीत् अशेषजगताम् अशेषजगताम्
श्रवणामृतं तत् श्रवणामृतं तत् वाचालकाहलसहम् वाचालकाहलसहम् बिरुदं तदा ते बिरुदं तदा ते गोदागिरिजा राज्यं तदा राज्यं तदा दशरथात् दशरथात् अनुरामतः प्राक् अनुरामतः प्राक् बिभ्राणया बिभ्राणया चरणरक्षिणी चरणरक्षिणी वीतखेदं वीतखेदं तुल्याधिकार भजनेन भजनेन बभूवधन्यो बभूवधन्यो वंशस्त्वयाम्ब वंशस्त्वयाम्भ मनुवंशमहीपतीनाम् मनुवंशमहीपतीनां विजयम वर्षाणि तानि वर्षाणि तानि वृषणो वृषलो न तपांसि तेपे न तपांसि तेपे बालो न बालो न कश्चिदपि कश्चिदपि मृत्युवशं जगाम मृत्युवशं जगाम राज्ये तवाम्ब राज्ये तवाम्ब रघुपुङ्गव रघुपुङ्गव पादरक्षे पादरक्षे नैवापरं नैवापरं प्रतिविधेयं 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 प्रतिविधेयम् अभूत् प्रसक्तम् अभूत् प्रसक्तम् भूमामुकुन्द विश्वं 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 त्वदाश्रित तदाश्रित पदाम्बुजसम्भवायां पदाम्बुजसम्भवायां यस्यां प्रतिष्ठितमिदं यस्यां प्रतिष्ठितमिदं मणिपादरक्षे पादरक्षे आसीत् आसीत् अनन्यशरणा अनन्यशरणा समये यथावत् ये यतावत् सापि त्वया अपि त्वया वसुमती सुमती विहितप्रतिष्ठा लिखितप्रतिष्ठा कमलारङ्गनाथन् प्रायेण प्रायेण रामविरह रामविरह व्यथिता तदानीं व्यदिता तदानीम् उत्सङ्गम् उत्सङ्गम् आश्रितवती आश्रितवती तव राज्यलक्ष्मीः तव राज्यलक्ष्मीः तामेव देवी तामेव देवी ननु जीवयितुं ननु जीवयितुम् जलार्द्राम् जलार्द्राम् अङ्गीचकार अङ्गीचकार भवति भवति भरतोपनीताम् भरतोपनीताम् देवकीगार वीरव्रत वीरव्रता प्रणयिनी तनयिनी प्रथमे रघूणाम् प्रथमे रघूणां प्राप्ते चिराय प्राप्ते चिराय भरते भरते व्रतमासिधारम् कृतमासिधारं त्यक्त्वा पदावने तत्त्वा पदावने तदा विविधान् तदा विविधान् विहारान् विहारान् एकासिकाव्रतम् एकाशिकाव्रतम् अपूर्वम् अपूर्वम् अवर्तयस्त्वम् वर्तयस्त्वम् நரசிம்மன் சொல்லலையா நீங்க? ராதா நரசிம்மன் நமஸ்காரம் நமஸ்காரம். சொல்லுங்களா? சொல்லு. சொல்லுங்க. காகுத்ஸ்த காகுஸ்த பாதவிரக பாதவிரக
प्रतिपन्नमौनां प्रतिपन्नमौनां निष्पन्दतां निष्पन्तताम् उपगतां उपगतां मणिपादरक्षे मणिपादरक्षे आश्वासयन्निव आश्वासयन्निव मुहुः बुहुः अर्थस्तदानीं वरदस्ततानीं शीतैः शीतैः अवीजयत अवीजयत चामरमारुतैस्त्वाम् चामरमारुदैस्त्वाम् அடுத்து யாரோ ரமாவா திரௌபதி ரமா யாரும் சொல்ல ராதா ஓகே यत्र क्वचित् यत्र क्वचित् विरहतोऽपि पदारविन्दं रक्ष्यं मया रघुपतेरिति भावयन्त्या निःशेषमेव सहसा मणिपादरक्षे निष्कण्टकं जगदिदं विदधे भवत्या नेक्स्ट पद्मा सूक्तம்ல இல்லையா அம்மா அடுத்து நானே சொல்லட்டுமா? சொல்லுங்க. ராமம் त्वया विरहितं भरतं च तेन त्रातुं पदावनि तदा यदभूत् प्रतीतं रामानुजस्य तव चाम्ब जगत्समस्तं जागर्दितेन खलु जागरणव्रतेन நெக்ஸ்ட் சொல்லாதவா யாரும் இல்லை, எல்லாரும் சொல்லிட்டா போல் இருக்கு. சொல்லாதவா யாரும் இல்லையா? நான் சொல்றேன் பிரேமா. சொல்லுங்கம்மா. அந்தப்புரே பரிஜனைஹி சமயோபயாதைஹி அபியர்ச்சிதா பவஸ்யா வினயோபபன்னைஹி சா கோசலேஸ்வர பதாவனி பூபதீனாம் சங்கட்டனம் மகுடபங்கிபிஹி அன்பபூஸ்வம் ஓகே. வெங்கடேசாய வேதாந்த குருவே நமஹ. ఓకే, ఇది అర్థం రేపు చెప్పుకుంటాము. అర్థం నాలుగు అనుసంధానం பண்ணலாம். கிட்டத்தட்ட நமக்கு 150 140 ஸ்லோகம் நமக்கு தெரிஞ்சிருக்கு. அவ்வளவு தூரம் இப்போ பெருமாள் அப்படியே 1000 ஸ்லோகத்தை கற்றுக் கொடுத்தா இனிமே அது காட்டு நமக்கு వేరే ఎరువే இல்லை. 1000 శ్లోకాలు దేవుడు మనల్ని బాగా అనుగ్రహిస్తే 1000 శ్లోకాన్ని హ్యాపీగా మనం కంఠస్థం చేసి పెట్టుకోవచ్చు. సో దీని అర్థం రేపు చెప్తాను.